जय श्रीराम। वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमान् अङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ राम चन्द्ररश्मिसमप्रभं मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभं मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्ष्यमाणा वैदेही प्रददौ वायुसूनवे अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्ष्यमाणा वैदेही प्रददौ वायुसूनवे अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्ष्यमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठाद्धारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः अवमुच्यात्मनः कण्ठाद्धारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारां च मुहुर्मुहुः अवमुच्यात्मनः कण्ठाद्धारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारां च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिर् अस्मिन्नेतानि सर्वशः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वशः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वशः।